ॐ शुक्लाम्भरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानां एकदन्तमुपास्महे। ॐ गणानां त्वा गणपतिगुं भवामहे कविं कवीनामुपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिभिस्सीदसाधनम्। ॐ श्रीमहागणाधिपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजनीवती धीरामवित्र्यवतु। श्रीमहासरस्वत्यै नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ नमो भगवते रुद्राय। ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यसेम देवहितैयदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। ॐ अधात पञ्चाङ्गरुद्राणान्यासपूर्वकं जपहोमार्चनाभिषेकविधिं या आख्यास्यामः। हरिः ॐ। ओङ्कारमन्तसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं तस्मै ओङ्काराय नमो नमः। नमस्ते देवदेवेश नमस्ते परमेश्वर नमस्ते वृषभारूढनकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ नमस्ते रुद्रमन्यव उतोतैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः। यात इषः शिवतमा शिवं बभूवते धनुः शिवाशरव्या यातवतया नो रुद्रमृडया। ॐ नमो भगवते रुद्राय। नमः ॐ पूर्वाङ्गरुद्राय नमः। महादेवं महात्मानं महापातकनाशनं महापापहरं वन्दे मकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ निधनपतये नमः। निधनपतान्तिकाय नमः। ऊर्ध्वाय नमः। ऊर्ध्वलिङ्गाय नमः। हिरण्याय नमः। हिरण्यलिङ्गाय नमः। सुवर्णाय नमः। सुवर्णलिङ्गाय नमः। दिव्याय नमः। दिव्यलिङ्गाय नमः। भवाय नमः। भवलिङ्गाय नमः। सर्वाय नमः। सर्वलिङ्गाय नमः। शिवाय नमः। शिवलिङ्गाय नमः। ज्वलाय नमः। ज्वललिङ्गाय नमः। आत्माय नमः। आत्मलिङ्गाय नमः। परमाय नमः। परमलिङ्गाय नमः। एतत्सोमस्य सूर्यस्य सर्वलिङ्गग्स्थापयति पाणिमन्त्रं पवित्रम्। ॐ नमो भगवते रुद्राय। मम ॐ दक्षिणाङ्गरुद्राय नमः। शिवं शान्तं जगन्नाथं लोकानुग्रहकारणं शिवमेकं परं वन्दे शिकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ शिं अपैतु मृत्युरमृतन्न आगन्वैवस्वतो नो अभयं कृणोतु। पर्णं वनस्पतेरिवाभिनश्यतागुं रयः सचतान्नस्य श्रीपतिः। ॐ नमो भगवते रुद्राय। सिं ॐ पश्चिमाङ्गरुद्राय नमः। वाहनं वृषभो यस्य वासुकी कण्ठभूषणं वामे शक्तिधरं वन्दे वकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ वां प्राणानां घ्रन्दिरसरुद्रो मा विशान्तकः तेनान्नेन आप्यायस्व। नमो रुद्राय विष्णवे मृत्युर्मे पाहि। ॐ नमो भगवते रुद्राय। वां ॐ उत्तराङ्गरुद्राय नमः। यत्र कुत्र स्थितं देवं सर्वव्यापिनमीश्वरं यल्लिङ्गं पूजये नित्यं यकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ यं यो रुद्रो अग्नौ यो अप्सु यवोषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु। ॐ नमो भगवते रुद्राय। यं ॐ ऊर्ध्वाङ्गरुद्राय नमः।
ॐ भूर्भुवस्सुवः ॐ नं तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् संवर्ताग्नतटिप्रदीप्तकनकप्रस्पद्दितेजोमयं गम्भीरध्वनिसामवेदजनकं ताम्राधरं सुन्दरम् अर्धेन्दुद्दितिलोलपिङ्गलजटाभारप्रबद्धोरगं वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं शूलिनः ॐ नमो भगवते रुद्राय नम ॐ पूर्वमुखाय नमः ॐ भूर्भुवस्सुवः ॐ मम् अघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः कालाभ्रभ्रवराञ्जनद्युतिनिभं यावृत्तपिङ्गेक्षणं कर्णोद्भासितभोगिमस्तकमणिप्रोद्गीर्णदंशाङ्कुरं सर्पप्रोतकपालसुक्तिसकलौ याकीर्णसच्चेखरं वन्दे दक्षिणमीश्वरस्य कुटिलभ्रूभङ्गरौद्रं मुखम् ॐ नमो भगवते रुद्राय मम ॐ दक्षिणमुखाय नमः ॐ भूर्भुवस्सुवः ॐ शिं सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्वमां भवोद्भवाय नमः प्रालेयाचलमिन्दुकुन्दधवलं गोक्षीरफेनप्रभं भस्माभ्यक्तमनङ्गदेहदहनज्वालावलीलोचनं ब्रह्मेन्द्राधिमरुद्गणैस्थितिपदैरभ्यर्चितं योगिभिः वन्देऽहं सकलं कलङ्करहितं स्थाणोर्मुखं पश्चिमम् ॐ नमो भगवते रुद्राय सिं ॐ पश्चिममुखाय नमः ॐ भूर्भुवस्सुवः ॐ वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकिरणाय नमो बलविकिरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो नोन्मनाय नमः गौरं कुङ्कुमपङ्किलं सुतिलकं व्यापाण्डुगण्डस्थलं भ्रूविक्षेपकटाक्षवीक्षणसंसक्तकरुणोत्पलं स्निग्धं बिम्बपलाधरं प्रहसितं नीलालकालङ्कृतं वन्दे पूर्णशशाङ्कमण्डलनिभं वक्त्रं हरस्योत्तरम् ॐ नमो भगवते रुद्राय वां ॐ उत्तरमुखाय नमः ॐ भूर्भुवस्सुवः ॐ यम् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो व्यक्ताव्यक्तगुणेतरं परतरं षट्त्रिंशतत्त्वात्मकं तस्मादुत्तमतत्त्वमक्षरमिति ध्येयं सदा योगिभिः ओङ्कारादिसमस्तमन्त्रजनकं सूक्ष्मादिसूक्ष्मं परं शान्तं पञ्चममीश्वरस्य वदनं खव्यापि तेजोमयम् ॐ नमो भगवते रुद्राय यम् ॐ ऊर्ध्वमुखाय नमः पूर्वे पशुपतिः पातु दक्षिणे पातु शङ्करः पश्चिमे पातु विश्वेशो नीलकण्ठस्तदोत्तरे ऐशान्यां पातु मां शर्वो ह्याग्नेय्यां पार्वतीपतिः नैऋत्यां पातु मां रुद्रो वायव्यान्नीललोहितः ऊर्ध्वेति लोचनः पातु अधरायां महेश्वरः एताभ्यो दशदिग्भ्यस्तु सर्वतः पातु शङ्करः नारुद्रो रुद्रमच्चयेतु न्यासपूर्वकं जपहोमार्चनाभिषेकविधिं व्याख्यास्यामः ॐ याते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुवासन्तमया गिरिशन्ताभिशाकसीः शिखायै नमः अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि तेषाघुं सहस्रयोजने वदन्वानि तन्मसि शिरसे नमः सहस्राणि सहस्रशो ये रुद्रा अधिभूम्यां तेषाघुं सहस्रयोजने वदन्वानि तन्मसि ललाटाय नमः अगुंसुषिषद्वसुरन्तरिक्षसद्धोता वेदि सदतिर्दुरो नसतो नृसद्वरसदुतसब्जोमसदब्जा गोजारुतजा अद्रिजारुतं बृहतु भ्रुवोर्मध्याय नमः त्र्यम्बकयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयममृतातु नेत्राभ्या नमः नमस्रुत्याय च पथ्याय च मक्काट्याय च नीप्याय च नमस्रोध्याय च सरस्याय च नमो नाध्याय च वैशन्ताय च कर्णाभ्या नमः मानस्तोकेतनये मान आयुषिमानो गोषुमानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वदीर्हविष्मन्तो नमसा विधेमते नासिकाभ्या नमः अवतत्यदनुस्त्वगुं सहस्राक्षशते शुधे निशीर्यशल्यानां मुखा
शिवो नः सुमना भव मुखाय नमः नीलग्रीवासिति कण्ठाः सर्वा अधः क्षमाचराः तेषागुं सहस्रयोजने वदन्वानि तन्मसि कण्ठाय नमः नीलग्रीवासिति कण्ठादिवगुं रुद्रा उपश्रिताः तेषागुं सहस्रयोजने वदन्वानि तन्मसि उपकण्ठाय नमः नमस्ते अस्त्वायुधाय नातताय दृष्णवे उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने या ते हेतिर्मीडुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा उपबाहुभ्यां नमः परिनो रुद्रस्य हेतिर्वृणक्तु परित्वेषस्य दुर्मतिरघायोः अवस्थिरामगवद्यस्तनुष्वमीड्वस्तोकाय तनयाय मृडया मणिबन्धाभ्यां नमः एतीर्धानि प्रसरन्तु सुकावन्तो निषङ्गिनः तेषागुं सहस्रयोजने वदन्वानि तन्मसि अस्ताभ्यां नमः सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः अङ्गुष्ठाभ्यां नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकिरणाय नमो बलविकिरणाय नमो बलाय नमो भलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः तर्जनेभ्यः नमः अघोरेभ्योदघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः मध्यमाभ्यः नमः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् अनामिकाभ्यः नमः ईशानः सर्वविद्यानाम् ईश्वर सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो कनिष्ठिकाभ्यां नमः नमो हिरण्यबाहवे नमो हिरण्यबाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतयेऽम्बिकापतये उमापतये पशुपतये नमो नमः करतलकरपृष्ठाभ्यां नमः नमो भक्किरिकेभ्यो देवानागुं हृदयेभ्यः हृदयाय नमः नमो गणेभ्यो गणपतिभ्यश्च वो नमः पृष्ठाय नमः नमस्तक्षभ्यो हृदकारेभ्यश्च वो नमः कक्षाभ्यां नमः नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमः पार्श्वाभ्यां नमः विज्यं धनुक्कपर्धिनो विशल्यो बाणवागुम् उत अनेशन्नस्येशव आभूरस्य निसङ्घतिः जठराय नमः हिरण्यगर्भः समवत्तताग्रयभूतस्य जातपतिरेक आसीत् सदाधारपृथिवीं ध्यामुते मां कस्मै देवाय हविषा विधेमां नाभ्यै नमः मीडुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधन्निदाय कृत्यं वसान आचर पिनाकं बिभ्रदागहि कट्यै नमः ये भूतानामधिपतयो विसिकाशक्कवर्धिनः तेषागुं सहस्रयोजने वदन्वानि तन्मसि गुह्याय नमः ये अन्नेषु विविध्यन्ति पात्रेषु पिबतो जनान् तेषागुं सहस्रयोजने वदन्वानि तन्मसि अण्डाभ्यां नमः सशिराजातवेदा अक्षरं परमं पदं वेदानागुं शिरवुत्तमं जातवेदसे शिरसि माता ब्रह्मभूर्भुवस्सु वरो अपानाय नमः मानो महान्तमुतमानो अर्भकं मानवुक्षन्तमुतमानवुक्षितं मानो वधेप्यतरं मोतमातरं प्रियामानस्तनुवोरुद्धरीरिषः ऊर्भ्यां नमः एष ते रुद्रभागस्तञ्जुस्वतेनावसेन परो मूजवतो ते ह्यवतरधन्वा पिनाकहस्तकृत्तिवासाः जानुभ्यां नमः सगुं सृष्टस्य स्वमपा बाहुशुद्ध्यूर्ध्वधन्वा प्रतिहिता विरस्ता बृहस्पते परिधीया रथेन रक्षोहामित्रागुम् अपबाधमानः जङ्गाभ्यां नमः विश्वं भूतं भुवनं चित्रं बहुधा जातं जायमानं च यतो सर्वो ह्येषरुद्रस्तस्मै रुद्राय नमो अस्तु गुल्पाभ्यां नमः ये पथां पतिरक्षय ऐलवृधा युव्युतः ये पदां पतिरक्षय ऐलवृधा युव्युतः तेषागुं सहस्रयोजने वदन्वानि तन्मसि पादाभ्यां नमः अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषको अहीगुश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः कवचाय नमः नमो बिल्मिने च कवचिने च नमस्रुताय सुश्रुतसेनाय च उपकवचाय नमः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अतो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः नेत्रत्रयाय वौषटो
प्रमुञ्च धन्वनस्त्वमुपयोरात्नियोर्ज्यां याश्च ते हस्तैषवः पराता भगवो वपाम् अस्त्राय पटो ययेतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्तिरे तेषाघुं सहस्रयोजने वदन्वानि तन्मसि इति दिग्बन्धः। ॐ नमो भगवते रुद्रायेति नमस्कारान्यसेतु। ॐ मूर्ध्न्यै नमः, नं नासिकायै नमः, ॐ ललाटाय नमः, घं कण्ठाय नमः, वं हृदयाय नमः, तें दक्षिणहस्ताय नमः, रुं वामहस्ताय नमः, ध्रां नाभ्यै नमः, यं पादाभ्या नमः। सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः। पादाभ्या नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकिरणाय नमो बलविकिरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः। ऊरुभ्यां नमः। अघोरेभ्योदघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। हृदयाय नमः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। मुखाय नमः। ईशानः सर्वविद्यानां ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। मूर्ध्यै नमः। ॐ अस्य श्रीहंसगायत्री स्तोत्रमहामन्त्रस्य आत्मा ऋषिः परमा आत्मा देवता अव्यक्तगायत्री छन्दः हंसगायत्री प्रसासिध्यद्दे हंसगायत्री जपे विनियोगः। हंसाम् अंगुष्ठाभि नमः। हंसीं तज्जनेभ्य नमः। हंसो मध्यमाभि नमः। हंसैं अनामिकाभि नमः। हंसौं कनिष्ठिकाभि नमः। हंसः करतलकरुष्टाभ्य नमः। हंसामृतयाय नमः। हंसेन शिरसे स्वाहा। हंसों शिखायै वषटो। हंसैं कवचाय हुं। हंसौं नेत्रत्रयाय वषटो। हंसः करतलकरुष्टं हंसः हस्त्राय पटो। ॐ भूर्भुवस्सुवरोमिति दिग्बन्धः। गमागमस्तं गमनादिशून्यं चिद्रूपदीपं तिमिरापहारं पश्यामि ते सर्वजनान्तरस्तन्नमामि हंसं परमात्मरूपं। देहो देवालयप्रोक्तो जीवो देवः सनातनः त्यजेदज्ञाननिर्माल्यं सोऽहं भावेन पूजयेतु। हंस हंसः परमहंसः सोऽहं हंसः सोऽहं हंसः। हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात्। हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात्। हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात्। हंस हंसेति यो ब्रूयाद्धंसो नाम सदाशिवः एवन्यासविधिं कृत्वा ततः सम्पुटमारभेत्। ॐ भूर्भुवस्सुवः। ॐ ॐ त्रातारमिन्द्रमवितारमिन्द्रगुं हवे हवे सुहवगुं सूरमिन्द्रम् उवेनुचक्रं पुरोहोतमिन्द्रगुस्वस्ति नो मघवाधात्विन्द्रः। ॐ नमो भगवते रुद्राय। ॐ ॐ पूर्वदिग्भागे इन्द्राय नमः। ॐ भूर्भुवस्सुवः। ॐ नं त्वन्नो अग्ने वरुणस्य विद्वान् देवस्य हेडो वयाचि श्रेष्ठाः यजिष्ठो वन्यतमस्सोषशानो विश्वाद्वेषागुंसि प्रमुग्ध्यस्मतो। ॐ नमो भगवते रुद्राय। नम ॐ आग्नेयदिग्भागे अग्नये नमः। ॐ भूर्भुवस्सुवः। ॐ ॐ सुगन्धः पन्थामभयं कृणोतु यस्मिन्नक्षत्रे यमयेति राजा यस्मिन्नेनमभ्यषिञ्चन्त देवाः तदस्य चित्रगुं हविषा यजामा। ॐ नमो भगवते रुद्राय। ॐ ॐ दक्षिणदिग्भागे यमाय नमः। ॐ भूर्भुवस्सुवः। ॐ भं असुन्वन्तमयजमानमिच्छस्तेन स्येत्यान्तस्करस्यान्वेषीम् अन्यमस्मदिच्च सातयित्या नमो देवि निरृते तुभ्यमस्तु। ॐ नमो भगवते रुद्राय। भं ॐ निरृतदिग्भागे निरृतये नमः। ॐ भूर्भुवस्सुवः। ॐ गं तत्त्वायामि ब्रह्मणा वन्दमानस्तदा स आस्ते यजमानो हविर्भिः अहेडमानो वरुणेह बौद्धृसगुं समान आयुप्रमोषीः। ॐ नमो भगवते रुद्राय। गं ॐ पश्चिमदिग्भागे वरुणाय नमः। ॐ भूर्भुवस्सुवः। ॐ वं
आनो नियुद्भ्यस्तनिभिरध्वरं सहस्रणीभिरुपयाहि यज्ञं वायो अस्मिन् हविषि मादयस्व योऽयं पात स्वस्तिभिः सदा नः ॐ नमो भगवते रुद्राय वं ॐ वायवदिग्भागे वायवे नमः ॐ भूर्भुवस्सुवः ॐ ते वयगुं सोमव्रते तव मनस्तनोषु बिभ्रतः प्रजावन्तो अशीमहि इन्द्राणी देवी सुभगा सुपत्नी ॐ नमो भगवते रुद्राय ते ॐ उत्तरदिग्भागे कुबेराय नमः ॐ भूर्भुवस्सुवः ॐ रुं तमीश आनञ्जगतस्तस्तु सस्पतिं धियं जन्ममवसे होमये वयं पूषाणो यदा वेदसामसद्रुदे रक्षिता पायुरदब्धस्वस्तये ॐ नमो भगवते रुद्राय रुं ॐ ईशानदिग्भागे ईशानाय नमः ॐ भूर्भुवस्सुवः ॐ द्रां अस्मे रुद्रा मेहना पर्वतासो उत्तहत्ये बरहूतौ शजोषाः यः संसते स्तुवते धायि वज्र इन्द्रज्येष्ठा अस्माम् अवन्तु देवाः ॐ नमो भगवते रुद्राय द्रां ॐ ऊर्ध्वदिग्भागे आकाशाय नमः ॐ भूर्भुवस्सुवः ॐ यं शोना पृथिव्यपवारुक्षरा निवेशनीं यच्चानः सर्मसप्रदाः ॐ नमो भगवते रुद्राय यं ॐ अधो दिग्भागे पृथिव्यै नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च त्रातारमिन्द्रमवितारमिन्द्रगुं हवे हवे सुहवगुं सोरमिन्द्रम् उवेनुचक्रं पुरोहोतमिन्द्रगुस्वस्तिनो मघवाधात्विन्द्रः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय ॐ पूर्वदिग्भागे ललाटस्थाने इन्द्राय नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च त्वन्नो अग्ने वरुणस्य विद्वान् देवस्य हेडो वयाशेष्टाः यजिष्ठो वन्यतमः शोषशानो विश्वाद्वेषागुंसि प्रमुग्ध्यस्मतो नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय नम ॐ आग्नेयदिग्भागे नेत्रस्थाने अग्नये नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च सुगन्धः पन्थामभयं कृणोतु यस्मिन्नक्षत्रे यमयेति राजा यस्मिन्नेनमभ्यषिञ्चन्त देवाः तदस्य चित्रगुं हविषाय जामां नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय ॐ दक्षिणदिग्भागे कर्णस्थाने यमाय नमः ॐ भूर्भुवस्सुवः ॐ भं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च असुन्वन्तमयजमानमिच्छस्तेन स्येत्यान्तस्करस्यान्वेषी अन्यमस्मदिच्च सातयित्या नमो देवि निवृते तुभ्यमस्तु नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय भं ॐ निवृत्तिग्भागे मुखस्थाने निवृतये नमः ॐ भूर्भुवस्सुवः ॐ गं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च तत्त्वायामि ब्रह्मणा वन्दमानस्तदा स आस्ते यजमानो हविर्भिः अहेडमानो वरुणेह बोद्धृसगुं समान आयुप्रमोषीः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय गं ॐ पश्चिमदिग्भागे बाहुस्थाने वरुणाय नमः ॐ भूर्भुवस्सुवः ॐ वं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च आनो नियुद्भिस्सतनेभिरध्वरं सहस्रणीभिरुपयाहि यज्ञं वायो अस्मिन् हविषि मादयस्व योऽयं पात स्वस्तिभिः सदा नः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय वं ॐ वायवदिग्भागे नासिकास्थाने वायवे नमः ॐ भूर्भुवस्सुवः ॐ ते नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च
वयगुं सोमव्रते तव मनस्तनोषु बिभ्रतः प्रजावन्तो अशीमहि इन्द्राणी देवी सुभगा सुपत्नी नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय तें ॐ उत्तरदिग्भागे जठरस्थाने कुबेराय नमः ॐ भूर्भुवः सुवः ॐ रुं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च तमीश आनञ्जगतस्तस्तु सस्पतिं धियं जन्ममवसे होमये वयं पोषाणो यदा वेदसामसद्धृधे रक्षिता पायुरदब्धस्वस्तये नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय रुं ॐ ईशानदिग्भागे नाभिस्थाने ईशानाय नमः ॐ भूर्भुवः सुवः ॐ द्रां नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च अस्मे रुद्रा मेहना पर्वतासो वुत्रहत्यै बरहूतौ सजोषाः यः संसते स्तुवते धायि वज्र इन्द्रज्येष्ठा अस्माम् अवन्तु देवाः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय द्रां ॐ ऊर्ध्वदिग्भागे मूर्धस्थाने आकाशाय नमः ॐ भूर्भुवः सुवः ॐ यं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च स्योना पृथिवी भवानृक्षरा निवेशनीं यच्चानः शर्मसप्रदाः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय यं ॐ अधोदिग्भागे पादस्थाने पृथिव्यै नमः ॐ भूर्भुवः सुवः ॐ अं विभूरसि प्रवाहणो रौद्रेणानीकेन पाहि मा आग्ने पिबृहि मा माहिगुंसीः ॐ नमो भगवते रुद्राय अं ॐ भूर्भुवः सुवरों शिखास्थाने रुद्राय नमः ॐ भूर्भुवः सुवः ॐ आं वह्निरसि हव्यवाहनो रौद्रेणानीकेन पाहि मा आग्ने पिबृहि मा माहिगुंसीः ॐ नमो भगवते रुद्राय आं ॐ भूर्भुवः सुवरों शिरसि स्थाने रुद्राय नमः ॐ भूर्भुवः सुवः ॐ इं स्वात्रोषि प्रचेता रौद्रेणानीकेन पाहि मा आग्ने पिबृहि मा माहिगुंसीः ॐ नमो भगवते रुद्राय इं ॐ भूर्भुवः सुवरों मूर्ध्निस्थाने रुद्राय नमः ॐ भूर्भुवः सुवः ॐ ईं तुदोषि विश्ववेदा रौद्रेणानीकेन पाहि मा आग्ने पिबृहि मा माहिगुंसीः ॐ नमो भगवते रुद्राय ईं ॐ भूर्भुवः सुवरों ललाटस्थाने रुद्राय नमः ॐ भूर्भुवः सुवः ॐ उसिगसि कवि रौद्रेणानीकेन पाहि मा आग्ने पिबृहि मा माहिगुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवः सुवरों नेत्रस्थाने रुद्राय नमः ॐ भूर्भुवः सुवः ॐ अङ्गारिरसि बम्बारी रौद्रेणानीकेन पाहि मा आग्ने पिबृहि मा माहिगुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवः सुवरों कर्णस्थाने रुद्राय नमः ॐ भूर्भुवः सुवः ॐ रुं अवस्युरसिधुवस्वा रौद्रेणानीकेन पाहि मा आग्ने पिबृहि मा माहिगुंसीः ॐ नमो भगवते रुद्राय रुं ॐ भूर्भुवः सुवरों मुखस्थाने रुद्राय नमः ॐ भूर्भुवः सुवः ॐ रुं स्यन्ध्यूरसि माज्जालीयो रौद्रेणानीकेन पाहि मा आग्ने पिबृहि मा माहिगुंसीः ॐ नमो भगवते रुद्राय रुं ॐ भूर्भुवः सुवरों कण्ठस्थाने रुद्राय नमः ॐ भूर्भुवः सुवः ॐ रुं सम्राडसि कृचाणो रौद्रेणानीकेन पाहि मा आग्ने पिबृहि मा माहिगुंसीः ॐ नमो भगवते रुद्राय रुं ॐ भूर्भुवः सुवरों बाहुस्थाने रुद्राय नमः ॐ भूर्भुवः सुवः ॐ रुं परिषद्योऽसि पवमानो रौद्रेणानीकेन पाहि मा आग्ने पिबृहि मा माहिगुंसीः ॐ नमो भगवते रुद्राय रुं ॐ भूर्भुवः सुवरों हृदयस्थाने रुद्राय नमः ॐ भूर्भुवः सुवः ॐ ऐं पृथक्वासि नमस्वा रौद्रेणानीकेन पाहि मा आग्ने पिबृहि मा माहिगुंसीः ॐ नमो भगवते रुद्राय ऐं ॐ भूर्भुवः सुवरों नाभिस्थाने रुद्राय नमः
ॐ भूर्भुवस्सुवः ॐ ऐं असंवृष्टोऽसि हव्यसूदो रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि मा माहिगुंसीः ॐ नमो भगवते रुद्राय ऐं ॐ भूर्भुवस्सुवरों कटिस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ऋतधामा सुवज्योतिरौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि मा माहिगुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरों ऊरुस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ब्रह्मज्योतिरस्य सुवद्दामा रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि मा माहिगुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरों जानुस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ अजो ओस्येकपात्रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि मा माहिगुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरों जङ्गास्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ अहिरसि बुध्नयो रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि मा माहिगुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरों पादस्थाने रुद्राय नमः त्वगस्तिगतैः सर्वपापैः प्रमुच्यते सर्वभूतेष्वपराजितो भवति ततो भूतप्रेतपिशाचबद्धब्रह्मरक्षयमदूतशाकिनी डाकिनी अग्निसर्पस्वापदशत्रु तस्करज्वराद्युपद्रवजोपघाता सर्वे ज्वलन्तं पश्यन्तु मां रक्षन्तु यजमां रक्षन्तु सकुटुम्बानां रक्षन्तु सर्वान् महाजनान् रक्षन्तु ॐ मनोज्योतिर्जषदामाज्यं विच्छिन्नै यज्ञगुं समिमं ददातु या यष्टावशसो निमुचश्चताः सन्ददामि हविषा घृतेन गुह्याहि नमः अवो ओदिग्निः समिधा जनानां प्रतिदेनुमिवायति मुषासं यः वा इव प्रवयामुज्जिहाना प्रवाणवस्य स्रतेनाकमच्चां नाभ्यै नमः अग्निर्मूर्धादिवः ककुत्पतिपृथिव्या अयम् अपागुं रेतागुं च जिन्वतीं हृदयाय नमः मूर्धानं दिवो अरतिं पृथिव्या वै ईश्वानरमृताय जातमग्निं कविगुं सम्राजमदितिं जनानामासन्नापात्रं जनयन्त देवाः कण्ठाय नमः मर्माणि ते वर्मभिश्चादयामि सोमस्त्वा राजावृतेनाभिवस्तां उरोर्वरीयो वरिवस्ते अस्तु जयन्तं त्वा मनुमदन्तु देवाः मुखाय नमः जातवेदा यदि वा पावकोऽसीं वैश्वानरो यदि वा वैदितोऽसीं सम्प्रजाभ्यो यजमानाय लोकम् ऊर्जं पुष्टिं ददद्भ्याववृत्स्वां शिरसे नमः ब्रह्मा आत्मन् वदसृजतां तदकामयतां समात्मना पद्येतीम् आत्मन्नात्मन्यत्यामन्त्रयतां तस्मै दशमगुं हूतप्रत्यशृणोतु सदशहूतो भवतु दशहूतो ह वै नामैषः तं वायेतं दशहूतगुं सन्तं दशहूतेत्याशिक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन्यत्यामन्त्रयतां तस्मै सप्तमगुं हूतप्रत्यशृणोतु स सप्तहूतो भवतु सप्तहूतो ह वै नामैषः तं वायेतं सप्तहूतगुं सन्तं सप्तहूतेत्याशिक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन्यत्यामन्त्रयतां तस्मै षष्ठगुं हूतप्रत्यशृणोतु स षड्ढूतो भवतु षड्ढूतो ह वै नामैषः तं वायेतगुं षड्ढूतगुं सन्तं षड्ढूतेत्याशिक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन्यत्यामन्त्रयतां तस्मै पञ्चमगुं हूतप्रत्यशृणोतु स पञ्चहूतो भवतु पञ्चहूतो ह वै नामैषः तं वायेतं पञ्चहूतगुं सन्तं पञ्चहूतेत्याशिक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन्यत्यामन्त्रयतां तस्मै चतुर्दगुं हूतप्रत्यशृणोतु स चतुर्हूतो भवतु चतुर्हूतो ह वै नामैषः तं वायेतं चतुर्हूतगुं सन्तं चतुर्हूतेत्याशिक्षते परोक्षेण परोक्षप्रियाय वहि देवाः तमब्रवीतुं त्वं वै मे नेदिष्टगुं हूतप्रत्यस्रौषीः त्वयैनानाख्यातारयिति तस्मान्नु हैनागुश्चतुर्हूतारयित्याचक्षते तस्मा आशुश्रूषपुत्रा नागुं हृद्यतमः नेदिष्टो हृद्यतमः नेदिष्टो ब्रह्मणो भवति एवं वेद आत्मने नमः
येनेदं भूतं भुवनं भविष्यत् परिगृहीतममृतेन सर्वं येन यज्ञस्त्रायते सप्तहोता तन्मे मनस्सिव सङ्कल्पमस्तु येन कर्माणि प्रचरन्ति धीरा यतो वाचा मनसा चारुयन्ति यः संयतमनुसयन्ति प्राणस्तन्मे मनस्सिव सङ्कल्पमस्तु येन कर्माण्यपशो मनीषिणो यज्ञे कृण्वन्ति वदधेषु धीराः यदपूर्वै यक्षमन्तः प्रजानां तन्मे मनस्सिव सङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतश्च यज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नऋते किञ्चन कर्म क्रियते तन्मे मनस्सिव सङ्कल्पमस्तु सुशारदिरस्वानि वयन्मनुष्या आन्ये नीयते भीसुभिर्वाजिन इव रुत्पतिष्ठं यदजिरञ्जिविष्टं तन्मे मनस्सिव सङ्कल्पमस्तु यस्मिन् रुचः सामयजोगुंसि यस्मिन् प्रतिष्ठारदनाभाविवाराः यस्मिग्गश्चित्तगुं सर्वमूतं प्रजानां तन्मे मनस्सिव सङ्कल्पमस्तु यदत्तषष्टं तिशतगुं सुवीरै यज्ञस्य गुह्यन्नवनाभमाय्यं न च पञ्चत्रिगुंशतै यत्परञ्च तन्मे मनस्सिव सङ्कल्पमस्तु यज्जाग्रतो दूरमुदैति दैवं तद् सुप्तस्य तदैवैति दूरङ्गमं ज्योतिषां ज्योतिरेकं तन्मे मनस्सिव सङ्कल्पमस्तु येनेदं विश्वं जगतो बभूव ये देवापि महतो जातवेदाः तदेवाग्निस्तमसो ज्योतिरेकं तन्मे मनस्सिव सङ्कल्पमस्तु येन द्यौ पृथिवी चान्तरिक्षं च ये पर्वताः प्रदिशो दिशश्च येनेदं जगद्व्याप्तं प्रजानां तन्मे मनस्सिव सङ्कल्पमस्तु ये मनोहृदये च देवा ये दिव्या आपो ये सूर्यरश्मिः ते श्रोत्रे चक्षुषि सञ्चरन्तं तन्मे मनस्सिव सङ्कल्पमस्तु अचिन्त्यं च प्रमेयं च व्यक्ताव्यक्तपरं च यतो सूक्ष्मतरं ज्ञेयं तन्मे मनस्सिव सङ्कल्पमस्तु एकादशशतं च सहस्रं चायुतं च नियुतं च प्रयुतं च अद्भुतं च यद्भुतं च तन्मे मनस्सिव सङ्कल्पमस्तु ये पञ्चादशशतगुं सहस्रमयुतं यद्भुतं च ते अग्निशितेष्टकाष्टकं शरीरं तन्मे मनस्सिव सङ्कल्पमस्तु वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् यस्य योनिं परिपश्यन्ति धीरास्तन्मे मनस्सिव सङ्कल्पमस्तु यस्त्यैतं धीरा पुनन्ति कवयो ब्रह्माणमेतं त्वा वृणुतुमिन्दुं स्थावरं जङ्गमं द्यौराकाशं तन्मे मनस्सिव सङ्कल्पमस्तु परात् परतरं चैव यत्पराश्चैव यत्परात् परतो ज्ञेयं तन्मे मनस्सिव सङ्कल्पमस्तु परात् परतरो ब्रह्मा तत्परात् परतो हरिः तत्परात् परतो दीचस्तन्मे मनस्सिव सङ्कल्पमस्तु या वेदादिषु गायत्री सर्वव्यापी महेश्वरी ऋग्यः सामादर्वैश्च तन्मे मनस्सिव सङ्कल्पमस्तु यो वै देवं महादेवं प्रयतः प्रणवः शुचिः यः सर्वे सर्ववेदैश्च तन्मे मनस्सिव सङ्कल्पमस्तु प्रयतः प्रणवोङ्कारं प्रणवं पुरुषोत्तमम् ओङ्कारं प्रणवात्मानं तन्मे मनस्सिव सङ्कल्पमस्तु योऽसौ सर्वेषु वेदेषु पठ्यते एह्यज ईश्वरः अकायो निर्गुणो ह्यात्मा तन्मे मनस्सिव सङ्कल्पमस्तु गोविर्जुष्टं दनेन ह्यायुषा च बलेन च प्रजया पशुभिः पुष्कराक्षं तन्मे मनस्सिव सङ्कल्पमस्तु त्र्यम्बकैजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतात् तन्मे मनस्सिव सङ्कल्पमस्तु कैलासशिखरे रम्ये शङ्करस्य शिवालये देवता आस्तत्र मोदन्ते तन्मे मनस्सिव सङ्कल्पमस्तु कैलासशिखरावासं हिमवद्गिरिकन्यकां नीलकण्ठं त्रिनेत्रं च तन्मे मनस्सिव सङ्कल्पमस्तु विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो हस्तवत विश्वतस्पातु संबाहुभ्यान्नमति सम्पतत्रैर्द्या वा पृथिवी जनयन् देव एकस्तन्मे मनस्सिव सङ्कल्पमस्तु चतुरो वेदानधीयीत सर्वशास्त्रमयं विदुः इतिहासपुराणान् तन्मे मनस्सिव सङ्कल्पमस्तु मानस्तोकेतनये मान आयुष्मानो गोषुमानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वदीर्हविस्मन्तो नमसा विदेमते तन्मे मनस्सिव सङ्कल्पमस्तु मानो महान्तमुतमानो अर्भकं मानवुक्षन्तमुतमानवुक्षितं
मानो वधे पितरं मोतमातरं प्रियामानस्तनुवो रुद्ररीर्षस्तन्मे मनः शिवसङ्कल्पमस्तु ऋतगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमस्तन्मे मनः शिवसङ्कल्पमस्तु कद्रुद्राय प्रचेतसे मीडुष्टमाय तव्यसे ओचेमचन्तमगुं हृदे सर्वो हि श्रुद्धस्तस्मै रुद्राय नमो अस्तु तन्मे मनः शिवसङ्कल्पमस्तु ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विसीमतः सुरुचो वेन आवह सबुद्ध्या उपमा अस्य विष्टा सतश्च योनिमशतश्च विवस्तन्मे मनः शिवसङ्कल्पमस्तु यः प्राणतो निमिषतो महित्वैकयद्राजा जगतो बभूव य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विदेम तन्मे मनः शिवसङ्कल्पमस्तु या आत्मदा बलदा यस्य विश्वोपासते वशतै यस्य देवाः यस्य छायावृतै यस्य मृत्युः कस्मै देवाय हविषा विदेम तन्मे मनः शिवसङ्कल्पमस्तु यो रुद्रो अग्नौ यो अप्सु यवोषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तन्मे मनः शिवसङ्कल्पमस्तु गन्धद्वारान्तरादर्शा नित्यपुष्ठाङ्करीशिनी ईश्वरीघुं सर्वभूतानां तामियोपह्वये श्रियं तन्मे मनः शिवसङ्कल्पमस्तु नमकञ्चमकञ्चैव पुरुषोक्तञ्च यद्विदुः महादेवं च तत्तुल्यं तन्मे मनः शिवसङ्कल्पमस्तु यैदगुं शिवसङ्कल्पगुं सदा ध्यायन्ति ब्राह्मणाः ते परं मोक्षं गमिष्यन्ति तन्मे मनः शिवसङ्कल्पमस्तु ॐ नमो भगवते रुद्राय शिवसङ्कल्पगुं हृदयाय नमः ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतै यच्च भव्यम् उतामृतत्तस्येषाणः यदन्नेनातिरोहति एतावानस्य महिमा अतो जायागुश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वपदैत्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वङ्घ्यक्रामतो शासनानसने अभि तस्माद्विराडजायतां विराजो अधिपूरुषः स जातो अत्यरिष्यतां पश्चाद्भूमिमधो पुरः यत्पुरुषेण हविषा देवायज्ञमतन्वतां वसन्तो अस्यासीदाज्यं ग्रीष्म यध्मस्य रद्धविः सप्तास्यासन् परिधयः त्रिसप्तसमिधः कृताः देवायज्ञं तन्वाणाः अबध्नन् पुरुषं पशुं तैयज्ञं वरेषि प्रोक्षन्नो पुरुषं जातमग्रतः तेन देवा अयजन्तां साध्या ऋषयश्च ये तस्मादिज्ञाः सर्वहुतः संभृतं वृषदाज्यं वसुगुस्तागुश्चक्रे वायव्यानो आरण्यान् ग्राम्याश्च ये तस्मादिज्ञाः सर्वहुतः वृचः सामानि जज्ञिरे छन्दाघुं च जज्ञिरे तस्मात् यजुस्तस्मादजायतां तस्मादस्वा अजायन्ताम् एके चोभयाधतः गावोह जज्ञिरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं व्यददुः कथिताव्यकल्पयन् मुखं किमस्य कौ बाहु कावूरूपाधा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरू तदस्य द्वैस्यः पद्यागुं शूद्रो अजाह्यतां चन्द्रमा मनसो जातः चक्षुः सूर्यो अजाह्यतां मुखादिन्दश्चाग्निश्च प्राणाद्वायुरजायतां नाभ्या आसीदन्तरिक्षं शीर्ष्णोऽध्यौ समवर्ततां पद्भ्यां भूमिर्दिशस्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यदास्ते धाता पुरस्ताद्यमुदा जहारां चक्रप्रविद्वान् पदिशस्ततस्रहां तमेवं विद्वानमृतः भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् तेह नाकं महिमानः सन्ते यत्र पूर्वे साध्याः सन्ति देवाः ॐ नमो भगवते रुद्राय पुरुषोक्तगुं शिरसे स्वाहा ॐ अद्य सम्भूत पृथिव्यैर्साच्चां विश्वकर्मणः संवर्तताधिं तस्य त्वष्ठा विदधद्रूपमेति
तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृत इह भवति नान्यः पन्था विदिते यनायां प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यः तपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमोर्चाय ब्राह्मये रुचं ब्राह्मं जनयन्तः देवा अग्रे तद्ब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे गिरीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अस्विनव्यात्तम् इष्टं मनीषाणाम् अमुं मनीषाणां सर्वं मनीषाणाम् ओ नमो भगवते रुद्राय उत्तरनारायणगुं शिखायै वषट् ॐ आशुस्सानो वृषभो न युध्मो घना घनः क्षोभनर्सर्षणीनां संक्रन्दनो निमिष एकवीरस्य तगुं सेना अजयः साकमिन्द्रः संक्रन्दनेन निमिषेण जुष्णुना युत्कारेण दुश्यवनेन दुष्णुना तदिन्द्रेण जयतसः सहद्वै युधो नरहिषु हस्तेन वृष्णा सहिषु हस्तैः सनिसङ्गिभिर्वसे सग्स्रष्टा सयुध इन्द्रो घनेन सगुं सृष्टसि सोमपा बाहुशुद्ध्योर्ध्वधन्वा प्रतिहिता विरस्ता बृहस्पते परिदीया रथेन रक्षोहामित्रागुम् अपबाधमानः प्रपञ्जन् सेना प्रवृणो युधाजयन्नस्माकमेध्यवितारधानां गोत्रभिदं गोविदं वज्रबाहुं जयन्तमज्ञप्रमुणन्तमोजसां युमगुं स जाता अनुवीरयद्वमिन्द्रगुं सखायोऽनुसगुं रबद्धम् बलविज्ञायस्तविरप्रवीरः सहस्वान् वाजी सहमानवुग्रः अभिवीरो अभिसत्त्वा सहोजा जैत्रमिन्द्रदमातिष्ठगोवितो अभिगोत्राणि सहसा गाहमानो दायो वीरस्य तमन्युरिन्द्रः दुश्चवनपृतनाशाडयोद्युद्योऽस्माकगुं सेना अवतु प्रयुस्सु दुश्चवनपृतनाषाढयुध्योऽस्माकगुं सेना अवतु प्रयुस्सु इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा यज्ञः पुर एतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो यन्त्वग्रे इन्द्रस्य वृष्णो वरुणस्य राज्ञादित्यानां मरुतागुं स्यद्दवुग्रं महामनसा भुवनच्यवानां घोषो देवानां जयतामुदस्तात् अस्माकमिन्दः समृतेषु ध्वजे स्वस्माकय्या इषवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्त्वस्मानुदेवा अवताहवेषु उद्दर्शयमगवन्नायुधानि सत्त्वनां मामकानां महागुंसीम् उद्धृत्रहन् वाजिनान्युद्रधानां जयतामेतु घोषः उपप्रेतजेतानस्थिरा वस्सन्तु बाहवः इन्द्रो वश्यर्म यच्चत्वना दृश्या यदा सदा अवसृष्टा परापतसरव्ये ब्रह्मसगुंसितां गच्छामित्रान् प्रविशमैषान् कञ्चनोच्छिषः मर्माणि ते वर्मभिश्चादयामि सोमस्त्वा राजामृतेनाभिवस्ताम् उरोर्वरीयो वरिवस्ते अस्तु जयन्तन्त्वा मनुमदन्तु देवाः यत्र बाणा सम्पतन्ति कुमारा विशिखा इव इन्द्रो नस्तत्र वृत्रः विश्वः शर्म यच्छतु ओ नमो भगवते रुद्राय आशुस्सुशानो अप्रतिरथं कवचायहुम् ॐ प्रतिपूरुषमेककपाला निर्वपत्येकमतिरिक्तय्यावन्तो गृह्या आस्मत्तेभ्यः कमकरं पशूनागुं शर्मासि शर्म यजमानस्य शर्म मे यच्चैकयेव रुद्रो न द्वितीयायतस्त आकुस्ते रुद्रपशुस्तञ्जुषस्त्वेषते रुद्रभागः सहस्वस्याम्बिकयां तञ्जुजस्व भेषजङ्गवेश्वाय पुरुषाय भेषजमधो अस्मभ्यं भेषजगुं सुभेषजै यदा सती सुगं मेषाय मेष्या अव आम्बरुद्रमदिमह्यवदेवन्त्रयम्बकं यदानश्रेयसकरद्यदानो वश्यसकरद्यदानः पशुमतकरद्यदानो व्यवसाय यातु त्रयम्बकैजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतातु येष ते रुद्रभागस्तञ्जुजस्वतेनावसेन परो मूजवतो तेह्यवतदधन्वापि नाकहस्तकृत्तिवासाः प्रतिपूरुषमेककपालान् निर्वपतिं जाता एव प्रजा रुद्रान् निर्वदयते एकमतिरिक्तं
जनिष्यमाना एव प्रजा रुद्रान् निर्वदयते एककपाला भवन्ति एकदैव रुद्रन् निर्वदयते नाभिघारयति यदभिघारयेतु अन्तरवचारणगुं रुद्रं कुर्यात् एकोल्मुखेन यन्ति तद्दिरुद्रस्य भागदेयम् इमान् दिशयन्ति एषा वै रुद्रस्य दिको स्वायामेव दिशि रुद्रन् निर्वदयते रुद्रो वा अपसुकाया आहुत्यै नातिष्ठताम् असौ ते पशुरिति निर्दिशेद्भ्यन्दिश्यात् यमेव द्वेष्ठीं तमस्मै पशुन्निर्दिशति यदि न द्विष्यात् आकुस्ते पशुरिति ब्रूयात् न ग्राम्यान् पशून् हिनस्ति नारण्यान् चतुष्पदे जुहोति एष वा अग्निना षड्बीषो नाम अग्निवत्येव जुहोति मध्यमेन पर्णेन जुहोति सृग्वेषाम् अधो खलु अन्तमेनैव होतव्यम् अन्तत एव रुद्रन् निर्वदयते एष ते रुद्रभागः सहस्रस्राम्बिकयेत्याह शरद्वा अस्याम्बिका स्वसां तया वा एष हिनस्ति युगुं हिनस्ति तयैवैनगुं सह शमयति बेहजङ्गव इत्याह यावन्त एव ग्राम्याः पशवः तेभ्यो बेहजं करोति अवा आम्बरुद्रमदिमहीत्याह आशिषमेवैतामास आस्ते त्रयम्बकै यजामह इत्याह मृत्योर्मुक्षीयमामृतादिति वा वै तदाह उत्किरन्ति भगस्य लीप्सन्ते मूते कृत्वा सजन्ति यथा जनय्यते वसङ्करोति तादृगेव ततो एष ते रुद्रबाह इत्याह निरवत्यै अप्रतीक्षमायन्ति अपः परिषिञ्चति रुद्रस्यान्तरहित्यै प्रवायेते एस्मान् लोकाच्चवन्ते ये त्र्यम्बकैश्चरन्ति आदित्यं चरुं पुनरेत्य निर्वपति यं वा अदितिः अस्यामेव प्रतितिष्ठन्ति। ओ नमो भगवते रुद्राय प्रतिपूरुषं बिभ्राडिति नेत्रत्रयाय वौषट्। ॐ त्वमग्ने रुद्रो असुरो महो दिवस्त्वगुं सिद्धो मारुतं पृक्ष ईशिषे त्वं वातैररुणैर्याचशङ्गयस्त्वं पूषा विदतः पाशिनुत्मना आवो राजानमद्वरस्य रुद्रगुं होतारगुं सत्ययजगुं रोदस्योः अग्निं पुरातनयित्रो रचित्नाद्धिरन्यरूपमवसे कृणुध्वम् अग्निर्होता निससादाय जीयानुपस्थे मातुः सुरभावुलोके युवा कविपुरनिष्ठरुता वा दत्ता कृष्णीनामुतमध्ययुद्धः साध्वीमकद्देववीतिन्नो अद्य यज्ञस्य जिह्वामविदामगुह्याम् स आयुराघ आसुरभिर्वसानो भद्रामकद्देवहूतिन्नो अध्याम् अक्रन्ददग्निस्तनयन्निवद्योः क्षामारेरिहद्वीरुदः समञ्झन् सद्यो जज्ञानो विहीमिद्यो अख्यदा रोदसी भानुना भात्यन्तः त्वे वसूनि पूर्वनीकहोतर्दोषावस्तोरेरिरे यज्ञियासः क्षामेव विश्वा भुवनानि यस्मिन् सगुं सौभगानि तदिरे पावके तुभ्यन्ता अङ्गिरस्तम विश्वा सुक्षितय पृदको अग्ने कामाय ये मिरे अस्यामतं काममग्ने तवोत्यस्यामरयुगुं रयुवः सुवीरम् अस्याम वाजमविवाजयन्त्योऽस्यामद्युम्नमजराजरन्ते श्रेष्ठय्यविष्टभारताग्ने एद्युमन्तमाभराम् वसो पुरुस्पृहगुं रयिं सस्वितानस्तन्यतो रोचनस्थ अजरेभिर्नाणदद्धिर्यविष्टः यः पावकः पुरुतमः पुरूणि पृदोन्यग्निरनुयाति वर्वन् आयुष्टे विश्वतो धदधयमग्निर्भरेण्यः पुनस्ते प्राण आयति परायक्ष्मगुं सुवामिते आयुर्दा अग्ने हविषोषुषाणो घृतप्रतीको घृतयो निरेधि घृतं पीत्वा मधुचारुगव्यं पितेव पुत्रमभिरक्षिताधिमम् तस्मै ते प्रतिहर्यते जातवेदो विशर्षणे अग्ने जनामि सुष्टितिं दिवस्परिप्रथमं जज्ञे अग्निरस्मद्वितीयं परिजातवेदाः तृतीयमप्सु नृमणा अजस्रमिन्दान येनञ्जरते स्वाधीः शुचिपावकवन्द्योऽग्ने बृहद्भिरोचसे त्वं घृतेभिराहुतः दृशानो रुक्मवर्या वद्यौ दुर्दर्शमायुश्रिये रुचाणः
तृषाणो रुक्मभुर्या वद्यौ दुर्दर्शमायुश्रिये रुचाणः अग्निरमृतो अभवद्वयोभिर्यदेनन्द्यौरजनयः सुरेताः आयदिते नृपतन्तेज आनुःसुचिरेतो निषक्त्यन्ध्यौरभीके अग्निः शब्दमणवद्यैयुवानग्स्वादयन् जनयः सोदयच्च स तेजीयसा मनसा त्वोत उत शिक्षस्वपत्यस्य शिक्षोः अग्नेरायो नृतमस्य प्रभूतौ भूयामते सुष्टुतयश्च वस्वः अग्ने सहन्तमामरद्युम्नः स प्रासहारयिं विश्वायच्चर्षणीरभ्यासा वाजेषु सा सहतु तमग्ने पृतना सहगुं रयुगुं सहस्व आभरां त्वगुं हि सत्यो अद्भुतो दाता वाजस्य गोमतः उक्षान्नाय वशान्नाय सोमपृष्ठाय वेदसे सोमैर्विधेयमाग्नये वद्माहि सोनो अस्यद्मसद्वा शक्रे अग्निर्जनसाज्यमान्नं सत्वन्नवोर्जसनवोर्जन् धाराजेवजेरवृक्षेक्षे स्यन्तः अग्न आयोगुंसि पवस आसुवोर्जमि सञ्चनः आरे भादस्वदुच्छुणाम् अग्ने पवस्वस्वपा अस्मे वच्चस्सु वीर्यं ददत्पोषगुं रयिं मयीम् अग्ने पावकरोचिषा मन्द्रया देवजिह्वया आदेवान् वक्षियक्षिषां सनः पावकदीदिवोऽग्ने देवागुं इहावः उपयज्ञगुं हविश्चनः अग्निः शुचिव्रततमः शुचिर्विप्रः शुचिकविः शुचिरोचत आहुतः उदग्ने शुचयस्तव शुक्राभ्राजन्त ईरते तव ज्योतिगुष्यच्चयः ॐ त्वमग्ने रुद्रो असुरो महो दिवः त्वगुं सद्दो मारुतं पृक्षयीशिषे त्वं वातैररुणैर्यासि सङ्घयः त्वं पूषा विदतः पाशिनुत्मनां देवा देवेषु श्रयध्वं प्रथमा द्वितीयेषु श्रयध्वं द्वितीयास्तृतीयेषु श्रयध्वं तृतीया चतुर्देषु श्रयध्वं चतुर्दा पञ्चमेषु श्रयध्वं पञ्चमा षष्ठेषु श्रयध्वं षष्ठा सप्तमेषु श्रयध्वं सप्तमा अष्टमेषु श्रयध्वं अष्टमा नवमेषु श्रयध्वं नवमा दशमेषु श्रयध्वं दशमा एकादशेषु श्रयध्वं एकादशा द्वादशेषु श्रयध्वं द्वादशा त्रयोदशेषु श्रयध्वं त्रयोदशा चतुर्दशेषु श्रयध्वं चतुर्दशा पञ्चदशेषु श्रयध्वं पञ्चदशा षोडशेषु श्रयध्वं षोडशा सप्तदशेषु श्रयध्वं सप्तदशा अष्टादशेषु श्रयध्वं अष्टादशा एकान्नविगुंसेषु श्रयध्वं एकान्नविगुंसा विगुंसेषु श्रयध्वं विगुंसा एकविगुंसेषु श्रयध्वं एकविगुंसा द्वाविगुंसेषु श्रयध्वं द्वाविगुंसास्त्रयोविगुंसेषु श्रयध्वं त्रयोविगुंसाश्चतुर्विगुंसेषु श्रयध्वं चतुर्विगुंसा पञ्चविगुंसेषु श्रयध्वं पञ्चविगुंसा षड्विगुंसेषु श्रयध्वं षड्विगुंसा सप्तविगुंसेषु श्रयध्वं सप्तविगुंसा अष्टाविगुंसेषु श्रयध्वं अष्टाविगुंसा एकान्नत्रिगुंसेषु श्रयध्वं एकान्नत्रिगुंसास्त्रिगुंसेषु श्रयध्वं त्रिगुंसा एकत्रिगुंसेषु श्रयध्वं एकत्रिगुंसा द्वा आत्रिगुंसेषु श्रयध्वं द्वात्रिगुंसा त्रयस्त्रिगुंसेषु श्रयध्वं देवा आस्त्रिरेकादशास्त्रिस्त्रयस्त्रिगुंसाः उत्तरे भवताम् उत्तरवर्त्मान उत्तरसत्त्वानः यत्काम इदं जुहोमि तन्मे समृद्ध्यताम् वयग्गस्यामपतयोरयीनाम् ॐ भूर्भुवस्व स्वाहा ॐ नमो भगवते रुद्राय त्वमग्ने शतरुद्रेयम् इति अस्त्राय पटो ॐ भूर्भुवस्सु वरोमिति दिग्बन्धः ॐ हगुंसुषिषद्वसुरन्तरिक्षसद्धोता वेदि सदतिधुर्धुरो न सतो नृसद्वरसदुसब्जो मसदब्जा गोजारुतजा अद्रिजारुतं बृहतो प्रतद्विष्णुस्तवते वीर्यायां मृगो न भीमः कुचरो गिरिष्ठाः यस्योरुषुस्त्रिषु विक्रमणेषु अधिक्षयन्ति भुवनानि विश्वां त्र्यम्बकयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतातु तस्सवितुर्वृणीमहे वयं देवस्य भोजनं श्रेष्ठगुं सर्वदातमं तुरम्भगस्य धीमहि विष्णुर्योनिं कल्पयतु त्वष्टा रूपाणि पिगुंसतु आशिञ्चतु प्रजापतिः धाता गर्भं दधातु ते
ॐ हिरण्यगर्भः समवर्तताग्रे भूतस्य जातपतिरेक आसीत् सदाधार पृथिवीं द्यामुते मां कस्मै देवाय हविषा विधेमां उरसा नमः ॐ ह्यः प्राणतो निमिषतो महित्वैकयद्राजा जगतो बभूव य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेमां शिरसा नमः ॐ ब्रह्मयज्ञानं प्रथमं पुरस्ताद्विसीमतः सुरुचो वेन आवह सबुद्ध्या उपमा अस्य विष्ठा सतश्च योनिमसतश्च विवह दृष्ट्या नमः ॐ महिध्यौ पृथिवी च न यमै यज्ञं विमिक्षतां पिपृतान्नो भरीमभिः मनसा नमः ॐ उपस्वात पृथिवीमुतध्यां पुरुत्राते मनुतां विष्टितं जगतो सदुन्दुबे सजोरिन्द्रेण देवैर्दूराद्धवीयो अपसेदशत्रूणो वचसा नमः ॐ अग्नेनय सुपदाराये अस्मान् विश्वानि देववयुनानि विद्वान् योद्यस्मज्जुहुराणमेनो भूयिष्ठान्ते नम भुक्तिं विधेमां पद्भ्या नमः ॐ याते अग्ने रुद्रयातनोस्तयानः पाहि तस्या आस्ते स्वाहा याते अग्ने यासया रजासया हरासया तनोर्वर्षिष्ठा गह्वरेष्टोग्रं वचो अपावदीं त्वेषं वचो अपावदेगुं स्वाहा कराभ्या नमः ॐ यमै यमः प्रस्तरमाहि सेधाङ्गिरोभिः पितृभिः संविधानः आत्वा मन्त्रा आकविशस्तावहन्त्वेनाराजन् हविषा मादयस्वां कर्णाभ्या नमः उरसा शिरसा दृष्ट्या मनसा वचसा तथा पद्भ्यां कराभ्यां कर्णाभ्यां प्रणामोऽष्टाङ्गमुच्यते ॐ शान्तिः शान्तिः शान्तिः।